శ్రీ వారాహి అమ్మవారి ద్వాదశ నామావళి వారాహి అమ్మవారు శీఘ్రంగా మన మీద కరుణ చూపిస్తారు పూజా విధానం తెలియకపోయినా సరే ఈ పన్నెండు నామాలను మనం ఉపయోగిస్తూ పువ్వులతో కానీ కుంకుమతో కానీ అమ్మవారు పూజ చేసుకోవచ్చునమాట ఓం పంచమ్యే నమ ఓం దండనాథాయై నమ ఓం సంకేతాయై నమ ఓం సమ నమః నమ ఓం సమయ సంకేతాయై నమ ॐ वाराह्यै नमः ॐ नमः ॐ शिवायै नमः ॐ वार्ताण्यै नमः ॐ महासेनायै नमः ॐ आज्ञाचक्रेश्वर्यै नमः ॐ नमः ॐ पञ्चम्यै नमः ॐ दण्डनादायै नमः ॐ सङ्केताय नमः ॐ समैश्वर्यै समयसङ्केताय नमः ाह्यै नमः ॐ नमः ॐ शिवायै नमः ॐ नमः ॐ महासेनायै नमः ॐ नमः ॐ नमः ॐ पञ्चम्यै नमः ॐ दण्डनादायै नमः ॐ सङ्केतायै नमः ॐ समैश्वर्यै नमः ॐ समयसङ्केताय नमः ॐ ह्यै नमः ॐ नमः ॐ शिवायै नमः ॐ नमः ॐ महासेनायै नमः ॐ आज्ञाचक्रेश्वर्यै नमः ॐ नमः ॐ पञ्चम्यै नमः ॐ दण्डनादायै नमः ॐ सङ्केताय नमः ॐ समैश्वर्यै समयसङ्केताय नमः ॐ ाह्यै नमः ॐ नमः ॐ शिवायै नमः ॐ नमः ॐ महासेनायै नमः ॐ नमः ॐ अरिज्ञै नमः ॐ पञ्चम्यै नमः ॐ दण्डनादायै नमः ॐ सङ्केतायै नमः ॐ समैश्वर्यै नमः ॐ समयसङ्केताय नमः ॐ नमः ॐ पौत्रिण्यै नमः ॐ शिवायै नमः ॐ नमः ॐ महासेनायै नमः ॐ आज्ञाचक्रेश्वर्यै नमः ॐ नमः ॐ पञ्चम्यै नमः ॐ दण्डनादायै नमः ॐ सङ्केताय नमः ॐ समैश्वर्यै नमः ॐ समयसङ्केताय नमः ॐ ाह्यै नमः ॐ नमः ॐ शिवायै नमः ॐ नमः ॐ महासेनायै नमः ॐ नमः ॐ नमः ॐ पञ्चम्यै नमः ॐ दण्डनादायै नमः ॐ सङ्केताय नमः ॐ सम नमः ॐ समयसङ्केताय नमः ॐ वाराह्यै नमः ॐ नमः ॐ शिवायै नमः ॐ नमः ॐ महासेनायै नमः ॐ आज्ञाचक्रेश्वर्यै नमः ॐ अरिज्ञै नमः ॐ पञ्चम्यै नमः ॐ दण्डनादायै नमः ॐ सङ्केतायै नमः ॐ समैश्वर्यै नमः ॐ समयसङ्केताय नमः ॐ नमः ॐ नमः ॐ शिवायै नमः ॐ नमः ॐ महासेनायै नमः ॐ आज्ञाचक्रेश्वर्यै नमः ॐ पञ्चम्यै नमः ॐ दण्डनादायै नमः ॐ सङ्केताय नमः ॐ ॐ समयसङ्केताय नमः ॐ ाह्यै नमः ॐ नमः ॐ शिवायै नमः ॐ नमः ॐ महासेनायै नमः ॐ आज्ञाचक्रेश्वर्यै नमः ॐ नमः ॐ पञ्चम्यै नमः ॐ दण्डनादायै नमः ॐ सङ्केताय नमः ॐ नमः ॐ समयसङ्केताय नमः ॐ वाराह्यै नमः ॐ पौत्रिण्यै नमः ॐ शिवायै नमः ॐ नमः ॐ महासेनायै नमः ॐ नमः ॐ नमः ॐ पञ्चम्यै नमः ॐ दण्डनादायै नमः ॐ सङ्केताय नमः ॐ समैश्वर्यै समयसङ्केतायै नमः ॐ वाराह्यै नमः ॐ नमः ॐ शिवायै नमः ॐ नमः ॐ महासेनायै नमः ॐ नमः ॐ अरिज्ञैन्नमः पर्वं श्रीवाराहीदेवी चरणारविन्दार्पणमस्तु